ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्तिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र त्रयोदशः पाठः गतपाठः प्रवृत्तः। अस्मिन् त्रयोदशे पाठे तत्र सर्वादौ अस्माभिः पूः सर्वयोर्दारिसहोः इति सूत्रं पठितम्। अस्य सूत्रस्य तत्र उदाहरणानि सर्वाणि अपि पठितानि, परन्तु ततः पूर्वं वस्तुतः वाचञ्यमपुरन्दरौ च इति एतत् सूत्रं विगतपाठे यदारब्धं तस्य अत्र सम्बन्धः कश्चन भवति। यतः तत्र पुरन्दर इति शब्दस्य तत्र सिद्धिः पूः सर्वयोर्दारिसहोः इत्यनेन सूत्रेण अपि जायते। अतः तत्र वाचञ्यमपुरन्दरौ च इत्यत्र पुरन्दर इति शब्दस्य साधनाय तत्र पूः सर्वयोर्दारिसहोः इति सूत्रम् अस्माभिः तत्र पठितम्। तत्र पुर अपि च सर्व इति एतत् कर्मण्युपपदे तत्र दारि इति ण्यन्तात् सः इति धातोः च खच प्रत्ययः भवति इति सूत्रस्य अर्थः। पुरन्दारयति इति पुरन्दरः, वाचञ्यमपुरन्दरौ च एतेन सूत्रेण तु तत्र अमन्तत्वं निपातितम् इत्यपि अस्माभिः न विस्मर्तव्यम्। तदनन्तरं भगे च दारेः इति काशिका इत्युक्तं। तत्र भग उपपदे दारि एतस्मादपि तत्र खचि सति भगन्तरः इति प्रयोगः साधनीयः इत्युक्तं। बाहुलकात् लब्धमिदम् इत्याहुः इति केचन कथयन्ति। अतः काशिका कृतः इदं वचनं बाहुलकात् लब्धं, नाम कृतो बहुलम् इत्यपि अस्ति खलु। कृत्य लुटो बहुलम् इति तु अस्ति एव, परन्तु कृतो बहुलम् इत्यपि अस्ति एव इति पठितं। भगन्तरः इति रूपं साधितं। ततः सर्वकूलाभ्रकरीषेषु कषः इति अग्रिमं सूत्रं पठितं। सर्वादिषु उपपदेषु कषधातोः खच् इति प्रत्ययः भवति। सर्वङ्कषः खलः, कूलङ्कषा नदी, अभ्रङ्कषो वायुः, करीषङ्कषा वात्या इमानि उदाहरणानि क्रमशः अत्र साधितानि। ततः मेघर्तिभयेषु कृञः इति अग्रिमं सूत्रं पठितं। मेघं करोति मेघङ्करः, हृतिं करोति ऋतिङ्करः, भयं करोति भयङ्करः इति मेघेषु उपपदेषु सत्सु कृञ धातोः प्रकृते खचि सति इमानि उदाहरणानि अस्माभिः साधितानि। तदनन्तरं क्षेमप्रियमद्रेण च इति सूत्रं पठितं। तत्र क्षेमप्रियमद्र इति एतेषु उपपदेषु सत्सु कृधातोः अणप्रत्ययः भवति, चकारात् खच् प्रत्ययः भवति। तदेव उक्तं तत्र एषु प्रियः अण स्यात् चात् खच्च। क्षेमङ्करः क्षेमकारः, प्रियङ्करः प्रियकारः, मद्रङ्करः मद्रङ्कारः इत्यादीनि उदाहरणानि तत्र साधितानि। वेति वाच्ये अणग्रहणं हेत्वादिषुटो मा भूदिति एतदर्थम् अत्र अणग्रहणं कृतं वर्तते, टप्रत्ययस्यापि बाधनाय इत्यर्थः। ततः तत्र उक्तं कथं तर्हि अल्पारम्भः क्षेमकरः इति चेत् कर्मणः शेषत्वविवक्षायां पचाद्यचि क्षेमकरः इत्यपि प्रयोगः सेत्स्यति इत्युक्तम्। ततः आशिते भुवः करणभावयोः इति अग्रिमं सूत्रं पठितम्। आशितशब्दे उपपदे भवतः
भवतेः खच् नाम भू इति धातोः खच् इति प्रत्ययः भवति इति अर्थः दृष्टः। आशितो भवति अनेन आशितं भव ओदनः इति एकम् उदाहरणं दृष्टम्। आशितस्य भवनम् आशितं भवः इति च उदाहरणान्तरं तत्र दृष्टम्। तत्र आशितं भवित्येव उदाहरणम् उभयत्रापि। यदि उदाहरणमेकमेव परन्तु आशितस्य भवनम् आशितं भवः इति तत्र उक्तं नैव। उदाहरणद्वयमस्ति खलु। करणे आशितः भवति अनेन इति आशितं भवः, भावे तु आशितस्य भवनम् इति आशितं भवः इति। अस्तु इति खजन्तम् अत्र उदाहरणद्वयं विशेषेण दृष्टं। ततः संज्ञायां भृतृजिधारिसहितपितमः इति सूत्रं पठितं। संज्ञायां गम्यमानायां भृ इत्यादिभ्यः धातुभ्यः कर्मण्युपपदे कच् प्रत्ययः भवति। विश्वं बिभर्ति इति विश्वम्भरः, विश्वम्भरा इति एकम् उदाहरणं। रथन्तरं साम इति प्लवनसन्तरणे इति धातुसम्बद्धम् उदाहरणम् इति पठितं। तत्र उक्तम् इह रथेन तरति इति व्युत्पत्तिमात्रं न तु अवयवार्थानुगमः। अवयवार्थः अत्र न स्वीक्रियते, व्युत्पत्तिमात्रं प्रदर्श्यते। यतः सामभागविशेषार्थे अयं शब्दः प्रयुज्यते। ततः पतिं वरा कन्या शत्रुञ्जयो हस्ती युगन्धरः पर्वतः शत्रुन् सहः शत्रुन् तपः अरिन्दमः इत्यादीनि च उदाहरणानि तत्र साधितानि। ततः दमिशमनायां तेन सकर्मक इत्युक्तं। मतान्तरे तु अन्तर्भाविनर्थो यन्दमिः क्व अरिन्दमः इत्यत्र अस्माभिः विचारः कृतः। तदनन्तरं गमश्च इति सूत्रं पठितं। गमिति धातोः कर्मण्युपपदे तत्र खच् प्रत्ययः भवति इति अस्माभिः पठितम्। अतः सुतङ्गमः इति तत्र उदाहरणं साधितं। संज्ञा कस्यचित् एषा भवति। ततः अन्तात्यन्ताद्भदूरपारसर्वानन्तेषुडः इति अग्रिमं सूत्रं पठितं। तत्रोक्तं संज्ञायाम् इति निवृत्तम् एषु गमेर्डः स्यात् बित्तुसामर्थ्यात् अभस्याविटेर्लोपः अन्तं गच्छतीत्यन्तगः इत्यादि। सर्वत्र पन्नयोरुपसङ्ख्यानं सर्वत्र गः पन्नं पततीति पन्नं पतितं गच्छतीति पन्नगः पन्नमिति पद्यते ह्यक्तान्तं क्रियाविशेषणम् इति पठितं। ततः वार्तिकमत्र इतोपि अग्रे पठितं। लोपश्च उरसो लोपश्च उरसा गच्छतीत्युरगः। ततः अनन्तरं अपि वार्तिकमेकं पठितं। सुदूरोरधिकरणे सुखेन गच्छतीत्यत्र सुगः दुर्गः। ततः अग्रे पुनः वार्तिकं पठितम्। अन्यत्र दृश्यते इति वक्तव्यं ग्रामगः। ततः पुनः वार्तिकान्तरम् उक्तं डे च विहायसो विहादेशो वक्तव्यः विहगः इत्यपि प्रयोगः तत्र साधितः। विहङ्गः विहङ्गमः इत्यादीनि तु उदाहरणानि अस्माभिः साधितानि एव सन्ति, परन्तु प्रकृते तत्र डप्रत्ययान्तानि अपि उदाहरणानि विशेषेण प्रकृते दृष्टानि इति एतावन्ति सूत्राणि पठितानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। सर्वत्र पन्नयोरिति सर्वशब्दे पन्नशब्दे चोपपदे गमेर्डस्योपसङ्ख्यानमित्यर्थः। उरस इति उर्सि उपपदे गमेर्ड उरश्शब्दान्त्यस्य लोपश्चेति वक्तव्यमित्यर्थः। सुदूरोरिति सुदूर अनयोरुपपदयोर्गमेर्डः स्यात् अधिकरणे वाच्ये इत्यर्थः। अन्यत्रापि दृश्यते इति अन्येष्वप्युपपदेषु अन्येभ्योऽपि धातुभ्यो डो दृश्यते इत्यर्थः। अनेनैव सिद्धे सर्वत्र पन्नयोः इत्यादि प्रपञ्चार्थमेव। एवञ्च सप्तम्याञ्जनेर्डः इत्यत्रापि अन्येष्वपि दृश्यते इति प्रपञ्चार्थमेव। डे चेति विहायसो विह इत्युक्तस्य खज् विषयत्वादिदं वचनं। विहग इति खचितु मुमि विहङ्गम इति रूपम् इति एतावत्पर्यन्तः च व्याख्याभागः अस्माभिः गते पाठे पठितः। एषः 12 पाठः पूर्वकृदन्तप्रकरणस्य अस्मत्क्रमे प्रवृत्तः अभूत्। अधुना तावत्
अस्य पूर्वकृदन्तप्रकरणस्य अस्माकं क्रमे 13 पाठः आरब्धः भवति। अग्रे सूत्रं पठनीयमस्ति। मूले व्याख्यायां च सूत्रं प्रदत्तं दृश्यते। आशिषिहनः इति। तत्र आशिषि इति सप्तम्यन्तं पदं भवति। सप्तमी विभक्तेः एकवचनान्तं भवति। हनः इति तु पञ्चम्यन्तं। हन् इत्येतस्य पञ्चमी विभक्तेः एकवचनान्तं भवति। आम्। प्रकृते कर्मण्यण इत्यतः कर्मणि, सुपिस्थः इत्यतः सुपि, अन्तात्यन्ताद्भदूरपारसर्वानन्तेषु डः इत्यतः डः धातोः प्रत्ययः परश्च एतच्च अनुवर्तते। तत्र व्याख्यायां सूत्रार्थः उच्यमानः अस्ति। कथयति कर्मण्युपपदे हन्तेर्डः स्यात् आशिषि गम्यमानायाम् इत्यर्थः। आशीर्वादार्थः अथवा आशिरर्थः यदा गम्यमानः भवति तदा कर्म उपपदं किञ्चन अपेक्षितं भवति। तादृश उपपदे सति हन् धातोः अयं प्रत्ययः डप् प्रत्ययः तत्र उदाहर्यते। शत्रुं बध्यात् शत्रुहः इति। तर्हि प्रकृते शत्रु इति कर्मण्युपपदे सति हन् धातोः डप् प्रत्ययः भवति। सम्यक्। तत्र शत्रु हन् आ ड इत्येतस्य अ अवशिष्य डप् प्रत्ययः च आशिषि हनः इत्यनेन। डित्तुसामर्थ्यात् अभस्यापि टेर्लोपः इति अन् नाम हन् इति धातौ अन् इति यः टिभागः तस्य लोपः भवति। शत्रु ह शत्रुः एवं शत्रुः विभक्तिकार्ये कृते सति शत्रुः इति प्रयोगः तत्र सिद्धः भवति। आशीर्वादः अस्ति अत्र। एवं खलु। ततः प्रत्युदाहरणम् अग्रे प्रस्तौति। मूले किं कथयति। आशिषि किं शत्रुघातः शत्रुं हन्ति इति अत्र विग्रहः सामान्यतया क्रियते। अत्र आशीर्वादार्थः नास्ति। तथा चेत् तर्हि विग्रहे तत्र शत्रुं वध्यात् इति विग्रहः उच्येत यथा उदाहरणे उक्तः। परन्तु इदं तु उदाहरणं न प्रत्युदाहरणम्। अत्र आशीर्वादार्थः नास्ति इति कृत्वा तत्र डप् प्रत्ययः भवति। डप् प्रत्ययः न अण् प्रत्ययः भवति। ततः अत्र विद्यमानस्य हकारस्य होहन्ते णिनेषु इत्यनेन कुत्वेन घकारः लभ्यते। हनस्थो चिण्णलोः इत्यनेन नकारस्य स्थाने तकारादेशः भवति इत्यादिकं सर्वमत्र द्रष्टव्यम्। अग्रे कथयति व्याख्याता अनेनैव सिद्धे सर्वत्र वन्नयोरुपसङ्ख्यानो इति पूर्वं पठितं खलु इत्यादि प्रपञ्चार्थमेव नैव तत्र नास्ति। तत्र मया पूर्वं पङ्क्तिः एषा पठ्यमाना अस्ति तथा नास्ति। मूले तु क्षन्तव्यं व्याख्यायाम् इति भावः। आशिषिहनः कर्मण्युपपदे हन्तेर्डः स्यात् आशिषि गम्यमानायाम् इत्यर्थः। शत्रुघातः इति साधितम् आशिरभावात् डाभावे अण् हनस्त इति तत्त्वं तत्सर्वं पठितम्। अस्तु तावदेव। इदानीं वार्तिकम् अग्रे वर्तते। तद् वार्तिकम् अस्माभिः पठनीयम् अस्ति। तत्र दारावाहन इति
व्याख्याता कथयति वार्तिकमिदं मूले पश्यामश्चेत् दारावाहनोऽनन्तस्य चटसंज्ञायाम् इति। दारु तत्र कथं दारौ दारावाहन इत्यस्ति खलु। व्याख्याता कथयति दारौ आहनः अण अन्तस्य इति छेदः, नाम विच्छिद्य कथयति। दारौ आहनः अण अन्तस्य एवं रीत्या विग्रहः क्रियते। तर्हि व्याख्याता कथयति अणसंनियोगेन तत्त्वविधानार्थम् इदं। कः तर्हि अर्थः कः अस्य वार्तिकस्य अर्थः कः इति चेत् दारौ इति सप्तम्यन्तम् अस्ति खलु इति चेत् दारु इति उपपदे सति उकारान्तम् इदम् उपपदं। दारु इति उपपदे सति तत्र आङ् पूर्वकः यः हन् धातुः तस्मात् आहनः पञ्चम्यन्तमस्ति। आहनः नाम आङ् उपसर्गपूर्वक हन् धातोः अण् इति प्रत्ययः भवति। अपि च किमुक्तम् अण् अन्तस्य च टः, अन्त्यः यः वर्तते तस्य स्थाने टकारान्तादेशः, नाम अन्तस्य स्थाने टकाराः इति आदेशः भवति इति वार्तिकस्य अस्य अर्थः भवति। अयमर्थः वस्तुतः मूले एव उच्यमानः वर्तते ग्रन्थकर्ता स्वयमेव। पश्यन्तु, दारौ उपपदे आङ् पूर्वात् हन्तेः अण् टकारान्तादेशो वक्तव्य इत्यर्थः इत्युक्तम्। हन् धातोः टकारान्तादेशः इति भावः। सम्यक्। तत्र उदाह्रियते दार्वाघाटः इत्युदाहृतम्। एवं खलु। तत्र दारु आहन्ति इति विग्रहः कर्तव्यः। इति विग्रहे सति दारु इति उपपदत्वात् आङ् उपसर्गपूर्वकात् हन् धातोः अणप्रत्ययः आदि तत्र अतोदहायाः इत्यनेन वृद्धिः। दारु आहट् दारु आहाट् दारु आहाह् तथा न हन् धातुः अस्ति खलु। पुनः वदामि, दारु आहन् इति खलु स्थितिः। दारु इदानीम् अनेनैव वार्तिकेन नकारस्य टकारादेशोऽपि दारु आहट् उपधः वृद्धिः। दारु आहाट् होहन्त्येणेषु इत्यनेन कुत्वं भवति, हकारस्य स्थाने घकारः। दारु आघाट् यणसन्धिः। दार्वा घाट् दार्वा घाट एवं खलु। इति प्रकृते प्रातिपदिकं सिद्धं भवति। अस्मात् विभक्तिकार्ये कृते सति दार्वाघाटः इति प्रयोगः तत्र सिद्धः भवति। दार्वाघाटः, दार्वाघाटौ, दार्वाघाटाः इति इमानि रूपाणि अत्र इति अयं विशेषः अत्र वार्तिके भवति। एवं खलु। शतपत्रकपक्षीविशेषः यः चञ्चुवा दारु आहन्ति, तत्र बृहच्छिद्रमेव करोति, ततः तत्र आवासादिकं करोति अथवा अण्डादिकम् अथवा स्वपरिवारं तत्र स्थापयति। वेदे भिन्नार्थे अपि अयं शब्दः प्रयुज्यते। मम पैतृकस्य ग्रामस्य तत्र सन्निकटे अयं ग्रामः कश्चन वर्तते। दार्वाघाट् इत्यपि केचन वदन्ति। दार्वाघाट्
इति केचन शार्ट्कट् द्वारा नाम लाघवेनापि वदन्ति दारुवा इत्यपि वदन्ति, परन्तु दार्वाघाट् इत्यपि वदन्ति। अतः सः ग्रामः मया अद्य स्मर्यमाणः वर्तते। कदाचित् इत्थमेव संस्कृतनाम तत्र जातं स्यात् कदाचित्। अस्तु, पक्ष्यर्थः एव स्वीकर्तव्यः इति न। स्थलविशेषः जनानां समुदायविशेषत्वेन दार्वाघाट् इति शब्देन व्यवह्रियमाणः स्यात्। दारुम् आहन्ति तत्र कः जनसमुदायः इति कृत्वा तादृशस्य ग्रामस्य नाम दार्वाघाट् इति कृतः स्यात् कदाचित्। पक्षी तु भवत्येव, पक्ष्यर्थस्तु प्रसिद्धः एव। अस्तु, सः अत्रत्यः विषयः न, किञ्चित् स्मृतम् अतः उक्तम्। अग्रे तत्र वार्तिकमस्ति। चारौ वा व्याख्याता कथयति चारौ वेति, कथयति वार्तिकमिदम् अर्थम् अपि कथयति। चारुशब्दे उपपदे आङ् पूर्वात् हन्तेः अण अन्तस्य च टः वा स्यादित्यर्थः। तर्हि तत्र मूले पश्यामश्चेत् चार्वाघाटः चार्वाघातः एवं खलु। नाम अण इति किमुक्तं, चारु उपपदे आङ् पूर्वात् हन्तेः अण अन्तस्य च टः वा स्यात्। आम्, टत्वस्य विकल्पः अत्र भवति, एवं खलु। अतः टत्वं यस्मिन् पक्षे भवति तत्र चार्वाघाटः इति टत्वाभावे तु चार्वाघातः इति। अन्या सर्वापि प्रक्रिया दार्वाघाट् इति शब्दवत् एव भवति। तत्र दारु इति उपपदं वर्तते, अत्र तु चारु इति उपपदं वर्तते इति अयमेव भेदः। समीचीनं। चारु आहन्ति, सम्यक्तया आहननं करोति इति यः सः चार्वाघाटः अथवा चार्वाघातः इति उभयथा अपि भवति। व्याख्याता अग्रे कथयति कर्मणि समि चेति। मूले वार्तिकं पश्यामः। कर्मणि समि च वार्तिकमिदं व्याख्याता कथयति अग्रे उक्तं वेति। मूले किमुक्तं, कर्मणि उपपदे सम्पूर्वात् हन्तेः उक्तं वा इत्यर्थः। उक्तं वेति किम्, अण अन्तस्य ट इत्यर्थः। नाम अण इति प्रत्ययः, अन्तस्य टादेशश्च इति भावः। कथयति चारौ इत्यस्य अनुवृत्तिनिवृत्तये कर्मणि इत्युक्तिः। नाम चारौ इति अधुना न सम्बध्यते। सम्यक् उदाह्रियते। वर्णान् संहति इति वर्णसङ्घाटः इत्यस्ति, एवं खलु। अत्र सङ्घाटः सङ्ग्रहविशेषः अत्र समुपसर्गपूर्वकात् हनधातोः विवक्षितः वर्तते। अतः वर्णानाम् एकत्रीकरणं करोति इत्यर्थे वर्णान् संहति इति विग्रहं कथयामः। वर्णसङ्घाटः तद् अणप्रत्ययः भवति, हन् इति धातोः च टत्वं भवति। वर्ण इति कर्म उपपदं भवति। अत्र तत्त्वाभावपक्षे वर्णसङ्घातः इति च साध्यते, एवं खलु। पदसङ्घातः पदं संहति इति विग्रहे पदसङ्घातः। पुनः टत्वपक्षे अपि यत्र रूपं वक्तव्यं पदसङ्घाटः इत्यपि वक्तुं शक्नुमः। एकमेव रूपं दत्तं, टत्वयुक्तं रूपं स्पष्टमेव इति कृत्वा न दत्तवान् ग्रन्थकारः। समीचीनम् इति एतद्वार्तिकगतः कश्चन विशेषः भवति। अग्रे मूले व्याख्यायाञ्च सूत्रं दृश्यते।
अपे क्लेशतमसोः इति। अपे इति सप्तम्यन्तं भवति। क्लेशतमसोः इति सप्तम्यन्तं भवति। तत्र क्लेशश्च तमश्च, क्लेशतमसी तयोः क्लेशतमसोः इति विग्रहः कर्तव्यः। कर्मण्यण् इत्यतः कर्मणि, सुपिस्थः इत्यतः सुपि, अन्तात्यन्तात् धतूर्पारसर्वानन्तेषु डः इत्यतः डः, आशिषिहनः इत्यतः हनः धातोः प्रत्ययः परश्च, एते च अधिकाराः अत्र लभ्यन्ते। सम्यक्। व्याख्याता कथयति आशिषिहनः इत्येव सिद्धे। किमर्थम् इदमित्यतः आह अनाशिरर्थम् इदम्। ततः पूर्वं सूत्रार्थः उक्तः खलु मूले, किम् अपपूर्वाद्धन्ते डः आशिषिहनः इत्यस्मात् हनः इत्येतस्यापि अनुवर्तनम् अत्र ग्राह्यम्। अपपूर्वात् तत्र हन्तेः डप्रत्ययः भवति क्लेशतमसोः, क्लेशार्थे तमोर्थे च गम्यमाने इति भावः। अपि च आशिषिहनः इत्यत्र आशीर्वादार्थे उक्तम्, अत्र तु आशीर्वादाभावार्थे अथवा अनाशिरर्थे इदमुच्यते, अथवा इदं सूत्रम् अनाशीरर्थं वर्तते इति एतस्य सूत्रस्य प्रयोजनं वर्तते इति भावः। एवं खलु। तर्हि तत्र उदाहरणं द्रष्टव्यं। मूलं पश्यामश्चेत् क्लेशापहः पुत्रः इत्यस्ति। तर्हि कथं विग्रहः? क्लेशम् अपहन्ति यः पुत्रः सः क्लेशापहः। तर्हि अत्र क्लेश इति कर्मण्युपपदे अप उपसर्गपूर्वकात् हन् धातोः डप्रत्ययः। ततः डित्तुसामर्थ्यात् अभस्यापिटेर्लोपे क्लेश आप ह क्लेशापह विभक्तिकार्ये कृते क्लेशापहः इति सिद्ध्यति। क्लेशार्थः अत्र गम्यमानः वर्तते। क्लेशम् अपहन्ति, अपोपसर्गपूर्वकात् प्रकृते क्लेशस्य अपाकरणार्थः गम्यते। तमोपहः सूर्यः। एवं खलु। पूर्वं मया उक्तं क्लेशतमसोः अर्थयोः इति न, तथा नास्ति खलु। अनाशीर्वादाः अत्र अर्थः, परन्तु क्लेश अपि च तमस् इति उपपदे सति इति भावः इति तत्र अर्थः ग्राह्यः। अतः मया पूर्वम् अन्यथा यदुक्तं तत् परिष्कार्यम्। अत एव क्लेशापहः इति सिद्ध्यति खलु, क्लेश इति उपपदे सति। एवं तमस् इति उपपदे सति अप इति उपसर्गपूर्वकात् हन धातोः डप्रत्यये सति तमोपहः इति सूत्रम् इति उदाहरणं तत्र सिद्धं भवति। अत्रापि डप्रत्ययः तथैव टिलोपः अत्र अवगन्तव्यः। तमस् इति सकारस्य रुक्तं भवति, उत्तम भवति, गुणादिकं कृत्वा पूर्वरूपं च कृत्वा तमोपहः, तमोपह इति प्रातिपदिकं सिद्धं भवति विभक्तिकार्ये कृते। तमोपहः इति उदाहरणं तत्र सिद्धं भवति। तमोपहः सूर्यः। ततः अग्रे अधुना द्रष्टव्यम्। सूत्रम् अग्रिमं पठ्यमानं वर्तते। सूत्रं दृश्यते मूले व्याख्यायाञ्च अग्रे कुमारशीर्षयोरणिनिः इति अस्ति। तत्र
कुमारशीर्षयोः इति सप्तमीविभक्तेः द्विवचनान्तं भवति। णिनिः इति प्रथमान्तं, कुमारश्च शीर्षञ्च, कुमारशीर्षे तयोः, कुमारशीर्षयोः। कर्मण्यण् इत्यतः कर्मणि, सुपि स्थः इत्यतः सुपि, आशिषि हनः इत्यतः हनः, धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। व्याख्याता सूत्रार्थं कथयति। अनयोः उपपदयोः हन्तेः णिनिः स्यात् इत्यर्थः। कुमार इति उपपदं, शीर्ष इति उपपदं च। नकारात् इकारः उच्चारणार्थः नाम णिन् इत्येव अस्ति इति भावः। नैव, णकारस्यापि इति संज्ञा भवति, इन् इत्येव अवशिष्यते इति भावः। तर्हि तत्र उदाह्रियते कुमारघाति इत्यस्ति। कोऽर्थः? कुमारं नाम विग्रहः कथं? कुमारं हन्ति इति विग्रहः। णिनेः णित्वं भवति इति कृत्वा अत उपधायाः इत्यनेन उपधावृत्तिः भवति। कुमारहात् इन् एवं खलु। होहन्तेर्णिन्नेषु इत्यनेन कुत्वं वा न वा। हनस्थो चिण्णलोः इत्यनेन तत्त्वं, नकारस्य तकारः। अतः कुमारघात् इन्, कुमारघातिन्। समीचीनं। विभक्तिकार्ये कृते नाम सौचेति इत्यनेन दीर्घादिकं कृत्वा कुमारघाती इति प्रथमाविभक्तेः एकवचने रूपं भवति। कुमारघातिनौ, कुमारघातिनः इत्यादीनि अन्यानि अपि रूपाणि अत्र सिद्धानि द्रष्टव्यानि इति तु कुमार उपपदे सति। अग्रे कथयति शिरसः शीर्षभावो निपात्यते नाम सूत्रे शिरस् इति शब्दस्य सकारान्तस्य स्थाने शीर्ष इति आदेशः निपात्यते। शीर्षघाती, तर्हि विग्रहः कथं? शिरः हन्ति इति विग्रहः। अतः एतेनैव सूत्रेण शिरस् इत्यस्य स्थाने शीर्ष इति आदेशः निपात्यते। ततः तादृशशीर्ष इति उपपदे सति हन् धातोः णिनि प्रत्यये सति शीर्षघातिन् इति पूर्ववदेव प्रातिपदिकमत्र सिद्धं भवति। एवं खलु। अत्र उपपदभेद एव वर्तते, अन्या प्रक्रिया समाना। शीर्षघाती इति रूपं सिद्धं भवति। शीर्षघातिनौ, शीर्षघातिनः इत्यादीनि अन्यानि अपि रूपाणि अत्र द्रष्टव्यानि। सम्यक्। इति एतत् सूत्रगतः कश्चन विशेषः भवति। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति। लक्षणे मूले पश्यामश्चेत् लक्षणे जायापत्योष्टक् इति दृश्यते सूत्रम्। तत्र लक्षणे इति सप्तम्यन्तं, सप्तमी विभक्तेः एकवचनान्तं भवति। जायापत्योः, जाया च अपत्यञ्च, जायापत्ये तयोः, नैव तथा नास्ति। जायापत्योः, जाया च पतिश्च, जायापती तयोः, जायापत्योः। एवं खलु। टक् टक् इति प्रथमान्तं भवति। तत्र कर्मण्यण् इत्यतः कर्मणि, सुपि स्थः इत्यतः सुपि, आशिषि हनः इत्यतः हनः, धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। व्याख्याता अग्रे कथयति लक्षणवती इति मूले द्रष्टव्यं। मूले पश्यामश्चेत् सूत्रार्थः उक्तः वर्तते। तत्र हन्तेः टक् स्यात्। हन् इति धातोः टक् भवति। लक्षणवति कर्तरि एवं खलु। लक्षणवान् यदि कर्ता भवति तदा
व्याख्याता अग्रे स्पष्टं करोति। लक्षणवति लक्षणवान् इति अर्थः कुतः आयातः इति तं रहस्यं विमोचयति व्याख्याता। कथयति सूत्रे लक्षणशब्दः अर्ष आद्यजन्तः इति भावः। एवं खलु। अर्ष आदिभ्यो च इति तद्धितेषु अस्माभिः मतुवर्थे अच प्रत्ययः पठितः। तादृशः नाम लक्षणम् अस्य वर्तते, लक्षणम् अस्मिन् वर्तते वा इत्येतस्मिन् अर्थे अजन्तः लक्षणशब्दः वर्तते अयम् इति भावः। अतः लक्षणवान् इति अर्थः आयाति। अतः हन्तेः टक् स्यात् लक्षणवति कर्तरि। लक्षणवान् यदि कश्चन कर्ता तादृशे तत्र उपपदे सति तत्र हन् धातोः टक् प्रत्ययः भवति इति उदाह्रियते। जायाघ्नो नाम आदौ जाया इति उपपदे सति उदाह्रियते। जायाघ्नो न इत्यस्ति। तत्र जाया इति उपपदे सति विग्रहः कथं जायान् हन्ति तल्लक्षणवान्। जाया इति उपपदे सति हन् धातोः टक् इति प्रत्ययः भवति। टकः अवशिष्यते। तत्र गमहनजनखनघसां लोपः इत्यनेन उपधः लोपः भवति। कुत्वात् होहन्तिरणन्येषु इत्यनेन कुत्वद्वारा हकारस्य घकारः भवति। जायाघन् अजायाघ्न विभक्तिकार्ये कृते जायाघ्नः इति प्रयोगः सिद्धः भवति। अत्र व्याख्याता कथयति जायाहननसूचकलक्षणवान् पुरुष इत्यर्थः इति। जायाहननसूचकलक्षणवान् नाम जायाहननं करिष्यति तादृशानि लक्षणानि अस्मिन् पुरुषे दृश्यन्ते इति कृत्वा अयं पुरुषः जायाघ्नः वर्तते। जाया अर्थात् पत्नी। अग्रे कथयति गमहन इति उपधः लोपः तत्तु पठितमेव। पति इति उपपदे सति हन् धातोः टकः उदाहरणमुच्यमानं वर्तते। मूले अस्ति न इति गत उदाहरणे न इति नाम पुरुषः। नृ इति शब्दः भवति। न नरौ नरः इत्यादि रूपाणि तत्र सिद्धानि भवन्ति। नृंः पाहि इत्यादौ अथवा अन्यत्रापि अस्माभिः अयं शब्दः सुष्ठु विचारितः वर्तते। आम् अग्रे पतिघ्नी स्त्री इत्यस्ति। पतिं हन्ति तल्लक्षणवती स्त्री। व्याख्याता कथयति पतिहननसूचनलक्षणवती इत्यर्थः। नाम तथा तस्याः लक्षणानि दृश्यन्ते पत्युः यानि हननमेव कुर्यात् इति। एवं खलु। टित्वात् ङीप् अत एव टकष्टित्वम् इति भावः। केन टिड्ढाण इत्यनेन इति भावः। अतः पतिघ्नी स्त्री इति तत्र सिद्धं भवति रूपम्। एतावान् विशेषः अस्मिन् सूत्रे भवति। अधुना अग्रे पश्यामः। अमनुष्य इति कथयति व्याख्याता। मूले पश्यामश्चेत् समग्रं सूत्रम् एवं वर्तते। अमनुष्यकर्तृके च इति। अमनुष्यकर्तृके इति सप्तम्यन्तं पदं भवति। सप्तमी विभक्तेः एकवचनान्तम् इदं पदं भवति। च इति अव्ययपदं भवति। न मनुष्यः अमनुष्यः कर्ता यस्य सः अमनुष्यकर्तृकः तस्मिन् अमनुष्यकर्तृके नञ्तत्पुरुषगर्भबहुव्रीः समासः प्रकृते भवति। तत्र व्याख्याता कथयति सूत्रार्थं कथयन्नस्ति। कर्मण्यनित्यतः कर्मणि सुपि स्थः इत्यतः सुपि लक्षणे जायापत्योष्टक इत्यतः टक् धातोः प्रत्ययः परश्चेत् एते च अधिकाराः अत्र लभ्यन्ते। अतः व्याख्यात्रा पठ्यमानसूत्रार्थः द्रष्टव्यः। कथयति अमनुष्यकर्तृके धात्वर्थे
वर्तमानात् हन्तेः कर्मण्युपपदे टग् इत्यर्थः। एवं खलु? नाम कर्मण्युपपदे सति मनुष्यभिन्नः कश्चन कर्ता भवति यदि हन धातोः तादृशात् हन धातोः टक् प्रत्ययः भवति इति सूत्रस्य अर्थः सरलतया अवगन्तव्यः। सम्यक् उदाह्रियते। जायाघ्नः तिलकालकः इति। तिलाकृतिकृष्णबिन्दुरित्यर्थः। जायाघ्नः तिलकालकः। इति भावः। तिलाकृतिकृष्णबिन्दुविशेषः भवन्ति खलु अस्माकं शरीरे तिलाः भवन्ति खलु, तादृशकृष्णाकृति तिलाकृतिकृष्णबिन्दुः सः जायाघ्नः वर्तते। यथा तत्र एवं फलं कथयन्ति खलु केचन, तव अस्मिन् पार्श्वे तिलम् अस्ति, एतेन तव या कापि हानिः न भविष्यति, परन्तु भवतः कस्यचित् सम्बन्धिनः हानिः अपायो वा भविष्यति इति कथयन्ति खलु। तादृशसन्दर्भे अयं प्रयोगः। काशिकायां तु अत्र जायाघ्नस्तिलकालकः, अत्रापि तदेव खलु, जायाघ्नस्तिलकालकः इति। तिलकालकः तिलाकृतिकृष्णबिन्दुरित्यर्थः। अस्तु, तर्हि तद् जाया इति उपपदे सति हन् धातोः टप्रत्यये जायाघ्नः इति प्रयोगः पूर्वदेव अत्र सिद्धः भवति। पतिघ्नीपाणिरेखा इत्युच्यते। तत्र व्याख्याता कथयति, पूर्वसूत्रस्य लक्षणवति कर्तरि प्रवृत्तिरिति भावः। अत्र तु लक्षणवान् कर्ता नास्ति, नाम लक्षणार्थः प्रकृते नास्ति इति भावः। अग्रे पतिघ्नी पाणिरेखा, रूपसिद्धिः पूर्वदेव, परन्तु अर्थभेदः वर्तते। काशिकायामपि इदमेव उदाहरणं तत्र लभ्यते। अत्र फलकथने इत्थमपि काचित् दृष्टिः कर्तुं शक्या। यथा चिन्तयन्तु, तत्र कौचन दम्पती कैश्चित् सैनिकैः दृष्टौ। तौ दम्पती कञ्चन अपराधं कृतवन्तौ भवतः, अथवा तयोः दम्पत्योः पत्युः पत्नी कञ्चन अपराधं कृतवती। सा अधुना दण्ड्या, तस्याः कृते दण्डः दातव्यः। सैनिकैः एतौ दम्पती कदाचित् दृष्टौ, एवं खलु। तयोः मनसि इदमासीत्, आम् तत्र तौ दम्पती आस्तां, तयोः यः पुमान् तस्य मुखे बिन्दुविशेषः आसीत्, कृष्णबिन्दुः विशेषः आसीत्। अतः यत्र तादृशौ दम्पती भवन्तः पश्येयुः, यस्य मुखे कृष्णबिन्दुः अस्ति, तस्य पत्नी अपराधिनी अस्ति, सः हननीया अथवा सः दण्ड्या, तस्याः मरणदण्डः दातव्यः इति एतादृशं किमपि जघन्य अपराधः अथवा दुष्टापराधं सः कृतवती स्यात्। तदा सः बिन्दुः यदि अवलोक्येत, तत्कारणात् तयोः दम्पत्योः परिचयः जायेत, तत्कारणात् तस्य बिन्दुवतः
पत्न्याः अपि परिचयः जायेत तस्याः हननं स्यात् इति कृत्वा जायाघ्नः सः तिलकालकः स्यात्। एवमेव पतिघ्नीपाणिरेखा इति तद्वदेव कस्याश्चित् स्त्रियः हस्ते रेखाविन्यासविशेषं कश्चन सम्यक्तया जानाति, तत्कारणात् तस्याः पत्युः अपि परिचयम् आवहति। आम्, एतादृशी रेखा आसीत् भोः, तस्याः हस्ते तस्याः यः पतिः तदा आसीत् सः दण्डनीयः, सः अपराधं कृतवान्। अतः यदि सैनिकाः अथवा न्यायदाता दण्डदाता तां रेखां पश्येत् तर्हि इदं जानीयात्, आम्, अस्याः सः पतिः, सः मारणीयः, सः दण्डनीयः। एवं रीत्या हस्तगतरेखा प्रसङ्गविशेषे सन्दर्भविशेषे पतिघ्नी भवितुम् अर्हति इति समन्वयस्य एकः प्रकारः। फलितज्योतिषिकाः तु अत्र भिन्नभिन्नफलादेशं कथयन्ति। तत् कथं सङ्गमनीयम् अथवा पूर्णतया सङ्गच्छते न वा सङ्गच्छते इति तु लोके तद्गतं प्रामाण्यं परिशीलनीयम् अथवा द्रष्टव्यम्। अस्तु, अग्रे इतोपि उदाहरणं ददाति। पित्तघ्नं घृतम्, एवं खलु अमनुष्यकर्तृके। तर्हि पश्यन्तु, नाम जायाघ्नः तिलकालकः पतिरेखा इत्येव उदाहरणं भवितुमर्हति इति नास्ति। पित्तघ्नं घृतम् इत्यपि उदाहरणं भवितुमर्हति खलु, वा न वा? घृतं पित्तं हन्तीति पित्तघ्नं, किम् इदं घृतम् इति भावः। अत्र घृतं यदस्ति तद् अमनुष्यकर्तृकं वर्तते। एवं कफघ्नं, पित्तघ्नं, एतादृशाः बहवः प्रयोगाः औषधशास्त्रे दृश्यन्ते। अपि च भाष्ये पश्यामश्चेत् भाष्ये जायाघ्नः, पतिघ्नी इत्यादृश एतानि उदाहरणानि एव न सन्ति। तत्र साक्षात् भिन्नः एव विचारः वर्तते। तत्र आदौ एव न्यूनतापरिहारवार्तिकमुच्यते। अप्रमाणिककर्तृके इति भाष्यं, ततः अप्रमाणिककर्तृ इति वाच्यम्, इहमाभूत नगरघातो हस्ति इत्यादयः तत्र विचाराः सन्ति। तथापि काशिकायां कौमुद्यां तु जायाघ्नः पतिघ्नी इत्यादयः प्रयोगः दृश्यन्ते। तेषां प्रयोगाणां समन्वय अथवा प्रयोग अथवा सिद्धिः नाम सिद्धिः प्रकृते तु जायते, परन्तु लोके तेषां प्रयोगः कस्मिन् सन्दर्भे भवितुमर्हति इति किञ्चन निदर्शनं मया अत्र प्रदर्शितं। फलितज्योतिषग्रन्थानुसारं च निदर्शनानि अत्र द्रष्टव्यानि। अथवा नाम एतादृशानि उदाहरणानि न सम्भवति भोः। पतिरेखा नाम रेखानुसारं रेखा पतिघ्नी कथं वा भवितुमर्हति, बिन्दुः तत्र जायाघ्नः कथं वा भवितुमर्हति इति यदि विप्रतिपत्तिः, तर्हि पित्तघ्नं घृतम् इति उदाहरणमस्ति एव। एतादृशानि अन्यानि बहूनि उदाहरणानि तत्र सिद्ध्यन्ति। पित्तघ्नी हरिद्रा इति साधयामः। एवं रीत्या अन्यानि अपि उदाहरणानि सम्भवन्ति। अस्तु, अग्रे मूले उच्यते अमनुष्ये इति किम्? आखुघातशूद्रः आखुं हन्ति इति आखुघातः। प्रकृते टक् न भवति, अणेव भवति। एवं खलु। ततः आदिवृद्धिः कुत्वं तत्त्वम् इत्यादिकं सर्वं भवति। नाम हो हन्तेर्णिन्नेषु हनस्थो चिण्णलोः टिड्ढाण इत्यादिकं सर्वं भवति। आखुघातः नाम आखु इति कर्मण्युपपदे आखुघातः इति च प्रयोगः प्रकृते सिद्धः भवति इत्यर्थः। समीचीनम्। अग्रे कथयति। अथ कथमिति व्याख्याता कथयति। अथ कथमिति मूले पश्यामश्चेत् अथ कथं बलभद्रः प्रलम्बघ्नः शत्रुघ्नः कृतघ्नः इत्यादि
कथयति प्रलम्बघ्नादौ हन्तेः मनुष्यकर्तृकतया टकः असम्भवादित्याक्षेपः समाधत्ते, नाम समाधानं करोति। अस्तु, अत्र बलभद्रादयः मनुष्यकर्तृकाः सन्ति, नाम बलभद्रादयः मनुष्यरूपाः कर्तारः सन्ति इति कृत्वा हन् धातुः मनुष्यकर्तृकः भवति, अतः टक् न स्यात् इति चेत् अस्तु, टकासाधनीयम् इति नास्ति, प्रत्ययान्तरम् उपायान्तरेण अत्र रूपं साधयितुं शक्यते, तदुच्यते। तत्र व्याख्याता कथयति समाधत्ते मूलविभुजादित्वात् सिद्धमिति। मूले पश्यन्तु, मूलविभुजादित्वात् सिद्धम्। कप्रत्ययेन इति भावः, कप्रत्ययेन सिद्ध्यति इति भावः। कप्रत्यये परतः तस्य अ इति अवशिष्यते। लम्बघ्नः सर्वत्र घ्न इति अस्ति, तदेव गमः इत्यादिना उपधः लोपः सर्वत्र द्रष्टव्यः, कुत्वम्, अतः प्रलम्बघ्नः, शत्रुघ्नः, कृतघ्नः इत्यादयः प्रयोगाः मूलविभुजादित्वात् तत्र कप्रत्यये सति सिद्ध्यन्ति। प्रलम्बं बलभद्रः प्रलम्बं हन्तीति प्रलम्बघ्नः, शत्रुं हन्तीति शत्रुघ्नः, कृतं हन्तीति कृतघ्नः इति विग्रहाः अत्र ज्ञेयाः। विशेष्यः बलभद्रेतरोपि कश्चन गृहीतुं शक्यः यथा प्रसङ्गम्। सम्यक्। ततः अग्रे कथयति ननु चोरधातोः हस्तीत्यादि कथम्। मूले किमस्ति? चोरघातो, नगरघातो, हस्ती इति कथं कथयति? घातो हस्तीति तु बाहुलकादणी। कुतः नाम एषु प्रयोगेषु विप्रतिपत्तिः का अस्ति, समस्या का अस्ति चेत् कथयति अमनुष्यकर्तृकत्वेन हन्तेष्टको दुर्वारत्वादित्यतः। नाम हस्ती कश्चन मनुष्यः तु नास्ति खलु, सः तु पशुः, अतः पतिघ्नी जायाघ्नः इतिवत् चोरघ्नः, नगरघ्नः इत्यादीनि साधनीयानि खलु, तथापि चोरघातः, नगरघातः इत्यादयः प्रयोगाः कथं वा सिद्ध्यन्ति इत्यतः किमाह बाहुलकादणीति कथयति। कृत्यलुटो बहुलम् इति बहुलग्रहणात् अणिसमाधेयम् इति भावः। नाम तत्र कृत्यलुटो बहुलम् इत्यत्र बहुलग्रहणाभावेऽपि सिद्धे बहुलग्रहणं कृतो बहुलम् इति ज्ञापयति इति पूर्वं कथितं खलु, अतः अत्र अयं टक् कृत् अपि बहुलं प्रवर्तते। नाम क्वचिन्न प्रवर्तते, क्वचिदत्र अन्यदेव प्रत्ययः एव अन्यः एव प्रवर्तते इति भावः। अतः चोरघातः, नगरघातः इत्यादयः प्रयोगाः अपि सिद्ध्यन्ति इति भावः। सम्यक्। इति एतावान् विशेषः अमनुष्यकर्तृके च इति सूत्रे भवति। इदानीम् अग्रिमं सूत्रं पठनीयं। मूले व्याख्यायाञ्च अग्रे सूत्रं दृश्यते। शक्तौ हस्तिकवाटयोः, क्वचित् कपाटयोः इत्यपि पाठः दृश्यते, परन्तु कौमुद्यां तु अत्र शक्तौ हस्तिकवाटयोः इत्येव पाठः दृश्यमानः वर्तते। तत्र शक्तौ इति शक्ति इति तिन्नान्तस्य इकारान्तस्य सप्तमीविभक्तेः एकवचनान्तं पदं भवति। ततः हस्तिकवाटयोः इति अपि सप्तम्यन्तं, सप्तमीविभक्तेः द्विवचनान्तं भवति। शक्तिश्च कवाटश्च, शक्तिकवाटौ तयोः, शक्तिकवाटयोः इति विग्रहः अत्र द्रष्टव्यः। कर्मण्यण् इत्यतः कर्मणि, सुपिस्थः इत्यतः सुपि, लक्षणे जायापत्योष्ठक इत्यतः टक्, धातोः प्रत्ययः परश्च, एते च अधिकाराः अत्र लभ्यन्ते। ततः अग्रे कथयति, नैव सूत्रार्थः द्रष्टव्यः खलु। मूले कथयति किं?
हन्तेष्टक् स्यात् छक्तौ द्योत्यायाम्। कदा नाम तत्र कर्मण्युपपदे सति हस्तिन् अपि च कपाट् इति उपपदे सति हन धातोः टक् प्रत्ययः भवति, शक्त्यर्थः यदि गम्यमानः भवति तदा इति सूत्रस्य अर्थः अवगन्तव्यः। हन्तेष्टक् स्यात् छक्तौ द्योत्यायाम् इति उक्तवान्, परन्तु हस्तिकवाटयोः उपपदयोः इत्यपि योजनीयम्। कथयति अग्रे, मनुष्यकर्तृकार्थमिदम्, अन्यथा अमनुष्यकर्तृके च इत्यनेन एव खलु सिद्ध्यति स्म, परन्तु मनुष्यकर्तृकार्थम् इदं सूत्रं वर्तते। तत्र उदाह्रियते, हस्तिघ्नो न, कः न? वीरप्पनः, सः हस्तिघ्नः आसीत् धूर्तः। तर्हि उदाहरणं दृष्ट्वा ज्ञायते पूर्वमपि एतादृशः अनाचारः आसीत्, एवं खलु। अर्थः, व्याख्याता अर्थं कथयति, हस्तिनं हन्तुं शक्तः इत्यर्थः। शक्त्यर्थोऽपि तत्र भवेत्। हस्तिन इति उपपदे सति, नाम कर्मण्युपपदे सति हन धातोः टकि सति तद् धातोः गमहन इत्यादिना लोपः, होहन्तरिण्येषु इत्यनेन कुत्वं तावदेव। न लोपः प्रातिपदिकान्तस्य इत्यनेन हस्तिन् इत्येतस्य नकारस्य लोपोऽपि द्रष्टव्यः। अतः हस्तिघ्न विभक्तिकार्ये कृते हस्तिघ्नः इति रूपं सिद्धं भवति। मूले तत्र हसि च इत्यादिना हस्तिघ्नो न इति दृश्यमानं वर्तते। न इति तु नृ इति शब्दस्य प्रथमाविभक्तेः एकवचनान्तं भवति इत्यपि वयं जानीमः। अग्रे कथयति, एवं कवाटघ्नः, कवाटघ्नश्चोरः। कवाटः अर्थात् द्वारविशेषः। तं कपाटं हन्ति अथवा तं कपाटं हन्तुं शक्तः अयं चोरः। कः भवति? अयं चोरः कः अस्ति? कवाटघ्नः वर्तते इति भावः। सम्यक्। तदेव पाठान्तरमपि कथयनस्ति, काशिकादिषु लभ्यते अयं पाठः, कपाटेति पाठान्तरम्, एवं खलु। तत्र शक्तौ हस्ति कपाटयोः, कवाटकपाटयोः उभयोः अर्थः समानः एव। तथा चेत् कपाटघ्नः चोरः इति रूपं तत्र सिद्धं भवति इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं वर्तते, व्याख्याता कथयति, पाणिगताडगौः, पाणिगताडगौ। मूले पश्यामश्चेत् पाणिगताडगौ शिल्पिनि इत्यस्ति। पाणिगताडगौ इति प्रथमाविभक्तेः द्विवचनान्तं रूपं भवति। शिल्पिनि इति सप्तम्यन्तं भवति। शिल्पिन् इति शब्दस्य शिल्पम् अस्य अथवा अस्मिन् वर्तते, शिल्पी तस्मिन् शिल्पिनि। नाम तत्र प्रकृते सूत्रस्य अर्थः नाम कः? पाणिघ इति शब्दः ताडघ इति शब्दश्च निपात्यते। तर्हि किं किम् अत्र निपात्यते इति तद्मूले अस्माभिः द्रक्ष्यते अग्रिमपाठे। व्याख्याता च अत्र किं किं कथयन् अस्ति तदपि सर्वं वयम् अग्रिमपाठे अत्र विचारयिष्यामः। अद्यतनपाठे तु अस्य सूत्रस्य आरम्भः केवलः सञ्जातः। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां। पूर्वार्धे कथितास्तु क्रियपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तत्र पूर्वकृदन्तप्रकरणस्यास्य अस्माकं क्रमे
अयं त्रयोदशः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।